इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको निक्षितः शास्त्री। आदौ मुख्य वार्ताः। वित्तमन्त्री निर्मला सीतारमण अवदत् यत् भारतं डिजिटल क्षेत्रे नवीन मानकं स्थापयति। राष्ट्रपति पदासीन श्रीमती द्रौपदी मुर्मू वर्या अद्य असमे विभिन्न परियोजनानां उद्घाटनम् आधारशिला स्थापनं च करिष्यति। जम्मू कश्मीर सर्वकारेण 36 पुलिसाधिकारिणः भ्रष्टाचाराभियोगे समयपूर्व सेवानिवृत्ताः कृताः। जम्मू कश्मीरस्य उपराज्यपालः मनोज सिन्हा 6th वरिष्ठ एशियन पैनकेक सिला चैम्पियनशिप इति प्रतियोगितायाः श्रीनगरे शुभारम्भं व्यदधात्। अपि च भारतीय महिला क्रिकेट दलं एशिया कप क्रिकेट प्रतियोगितायाः निर्णायक द्वन्द्वे श्रीलंका महिला दलं विरुध्य श्वः क्रीडिष्यति। वित्तमन्त्री निर्मला सीतारमण अवदत् यत् भारतं डिजिटल क्षेत्रे नवीन मानकं स्थापयति, तथा च तत्र एकः विश्वासः यत् वैश्विक आर्थिक अनिश्चिततासु सत्सु अपि स्थिरतायुतः देशः भविष्यति। सा अवदत् विकासकार्याणि प्राचुर्येण स्युः, एतदर्थं 23-24 वर्षयोः आधिक्येन तत्र धनं व्ययीकरिष्यते। आगामि केन्द्रीय व्यय धनराशि प्रावधानं सावधानतः करिष्यते, येन च विकासगतिः अवरुद्धा न स्यात्। सुश्री सीतारमणः वाशिंगटन मध्ये एकस्मिन् कार्यक्रमे विषयम् अमुं प्रतिपादितवती। अग्रिम व्यय धनराशौ अस्मिन् विषयेऽपि अवधानं करिष्यते यत् मुद्रास्फीति इत्यतः जायमान समस्याः अपि समाधिताः स्युः। राष्ट्रपतिः द्रौपदी मुर्मुः असमप्रदेशस्य द्विदिवसीय यात्रायां प्रवर्तते। अद्य सा गुवाहाटी नगरे श्रीमन्त शंकरदेव कलाक्षेत्रतः 3000 आंगनवाड़ी केन्द्राणाम् उद्घाटनं करिष्यति, अपि च मिशन सौभाग्य इत्याख्यस्य शुभारम्भं विधास्यति। सा अद्य स्वीय द्वितीय दिवसे यात्रायां विविध कार्यक्रमेष् सहभागितां करिष्यति। ह्यः राष्ट्रपति पदासीनायाः श्रीमती द्रौपदी मुर्मू वर्यायाः केन्द्र राज्य सर्वकारयोः विभिन्न परियोजनानाम् उद्घाटनं आधारशिलास्थापनं सुपर संगणक सौविध्य परम कामरूप IIT गुवाहाट्याम् उच्च शक्ति सम्पन्न माइक्रोवेव घटकीय प्रारूपाणाम् आरम्भः विहितः। धुबरी मध्ये च चिकित्सकीय महाविद्यालयस्य, असमस्य डिब्रूगढ़े, मध्यप्रदेशस्य च जबलपुरे राष्ट्रिय जीव विज्ञान संस्थानस्य क्षेत्रीय संस्थायाश्च लोकार्पण आधारशिला स्थापन कार्यक्रमाः आसन्। जम्मू कश्मीरस्य उपराज्यपालः मनोज सिन्हा 6th वरिष्ठ एशियन पैनकेक सिला चैम्पियनशिप इति प्रतियोगितायाः श्रीनगरे शुभारम्भं व्यदधात्। अस्यां प्रतियोगितायां भिन्नेभ्यः देशेभ्यः 150 क्रीडकाः प्रतिभागितां कुर्वन्ति। स्वोद्बोधने उपराज्यपालः क्रीडा समायोजकानां आभारं प्रकटीकृतवान्, तथा च अभ्यागतेभ्यः क्रीडकेभ्यः जम्मू कश्मीरस्य सौन्दर्यावलोकनार्थम् अपि न्यवेदयत्। प्रधानमन्त्री नरेन्द्रमोदी ऐषमः राष्ट्रिय क्रीडासु प्रतिभागी क्रीडकेभ्यः शुभकामनाः अयच्छत्, अपि च विजेतृभ्यः क्रीडकेभ्यः वर्धापनानि। राष्ट्रिय क्रीडां प्रति प्रधानमन्त्रिणा उक्तं यत् प्रतिभागिभिः आधारभूत संरचनायाः व्यापक रूपेण प्रशंसा कृता। क्रीडाः जागरूकतां वर्धितुं, प्लास्टिक अवकरे न्यूनताम् आनेतुं, स्वच्छतां प्रति जागरूकतायै च स्मरिष्यन्ते। जम्मू कश्मीर सर्वकारेण 36 पुलिसाधिकारिणः भ्रष्टाचाराभियोगे समयपूर्व सेवानिवृत्ताः कृताः। इमे सर्वे नियमान् उल्लङ्घ्य कार्यं कुर्वन्ति स्म। एते अधिकारिणः स्वसेवाकार्यात् अनुपस्थिताः तथा च अन्यासु गतिविधिषु संलिप्ताः आसन्। भारतीय महिला क्रिकेट दलं एशिया कप क्रिकेट प्रतियोगितायाः निर्णायक द्वन्द्वे श्वः श्रीलंका महिला दलं विरुध्य क्रीडिष्यति। अन्ते मुख्यवार्ताः पुनरेकवारम्। वित्तमन्त्री निर्मला सीतारमणः अवदत् यत् भारतं डिजिटल क्षेत्रे नवीन मानकं स्थापयति। राष्ट्रपति पदासीन श्रीमती द्रौपदी मुर्मू वर्या अद्य असमे विभिन्न